गणपतये नमः। श्रीनारायण हृदय स्तोत्रम्। अस्य श्रीनारायण हृदय स्तोत्र महामन्त्रस्य भार्गव ऋषिः अनुष्टुप् छन्दः श्रीलक्ष्मीनारायणो देवता। ॐ बीजं नमः शक्तिः नारायणायेति कीलकं श्रीलक्ष्मीनारायण प्रीत्यर्थे जपे विनियोगः। अथ ध्यानम्। उद्यातादित्यसङ्काशं पीतवासं चतुर्भुजं शङ्खचक्रगदापाणिं ध्यायेल्लक्ष्मीपतिं हरिं। त्रैलोक्याधारचक्रं तदुपरि कमठं तत्र चानन्तभोगी। तन्मध्ये भूमिपद्माङ्कुशशिखरदलं कर्णिकाभूतमेरुं तत्रस्थं शान्तमूर्तिं मणिमयमकुटं कुण्डलोद्भासिताङ्गं लक्ष्मीनारायणाख्यं सरसिजनयनं सन्ततं चिन्तयामि। अथ मूलाष्टकम्। ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तुते। नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायण नमोऽस्तुते। नारायणः परं धाम ध्यानं नारायणः परः नारायण परो धर्मो नारायण नमोऽस्तुते। नारायणः परो देवो विद्या नारायणः परः विश्वं नारायणः साक्षान् नारायण नमोऽस्तुते। नारायणाद्विधिर्जातो जातो नारायणाद्भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तुते। रविर्नारायणस्तेजश्चन्द्रो नारायणो महः वह्निर्नारायणः साक्षान् नारायण नमोऽस्तुते। नारायण उपास्य स्यात् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं हरिर्नारायणः शुद्धो नारायण नमोऽस्तुते। प्रार्थनादशकम्। नारायणत्वमेवासि दहराख्ये हृदि स्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः। त्वदाज्ञां शिरसा कृत्वा भजामि जनपावनं नानोपासनमार्गाणां भवकृद्भावबोधकः। भावार्थकृद्भवातीतो भवसौख्यप्रदो मम त्वन्माया मोहितं विश्वं त्वयैव परिकल्पितं। त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेतां च पुरस्कृत्य सर्वकामान् प्रदर्शय। न मे त्वदन्यस्त्रातास्ति त्वदन्यन्न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यवर्धनम्। यावत् सांसारिको भावो मनस्थो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वथा सर्वदा विभो। पापिनामहमेवाग्र्यो दयाळूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोत्र जगत्त्रये। त्वयाहं नैव सृष्टश्चेन्न्यस्यात् तव दयाळुत आमयो वा न सृष्टश्चेत् औषधस्य वृथोदयः। पापसङ्घपरिश्रान्तः पापात्मा पापरूपधृक् त्वदन्यः कोत्र पापेभ्यस्त्रातास्ति जगतीतले। त्वमेव माता च पिता त्वमेव
त्वमेव बन्धुश्च सखा त्वमेव त्वमेव सेव्यश्च गुरुस्त्वमेव त्वमेव सर्वं मम देवदेव प्रार्थनादशकं चैव मूलाष्टकमतः परं यः पठेत् शृणुयान्नित्यं तस्य लक्ष्मी स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मी हृदयकं स्तोत्रं यदि चेतत् विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यति सर्वदा एतत् संकलितं स्तोत्रं सर्वकामफलप्रदं लक्ष्मी हृदयकं चैव तथा नारायणात्मकं जपेद्यः संकलीकृत्य सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदयमादौ जप्त्वा ततः परं लक्ष्मी हृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीनुतिं जपेत् पुनर्नारायणं जाप्यं संकलीकरणं भवेत् एवं मध्ये द्विवारेण जपेत् संकलितं तु तत् लक्ष्मी हृदयकं स्तोत्रं सर्वकामप्रकाशितं तद्वज्जपादिकं कुर्यादेतत् संकलितं शुभं सर्वान् कामान् वाप्नोति आधिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यान्न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं प्राप्तं ब्रह्मादिकैः पुरा तस्मात् सर्वप्रयत्नेन गोपयेत् साधयेत् सुधीः यत्रैतत् पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं भूतपैशाच वेताळ भयं नैव तु सर्वदा लक्ष्मी हृदयकं प्रोक्तं विधिना साधयेत् सुधीः भृगुवारे च रात्रौ च पूजयेत् पुस्तकद्वयं सर्वथा सर्वदा सत्यं गोपयेत् साधयेत् सुधीः गोपनात् साधनाल्लोके धन्यो भवति तत्त्वतः इत्यथर्वणरहस्ये उत्तरभागे नारायणहृदयस्तोत्रं सम्पूर्णम्। रघुनन्दन रघुरघुनन्दन रघुवर सेवन रघुपति चायन शतयोजन शतशतयोजन